हा? ओम विष्णुर्वषट्कारो भव्य भगत्प्रभु भूतकृत भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमात्मा योगो योगविदानेता प्रधान पुरुषेश्वरः नारसिंह श्रीमान् केशव पुरुषोत्तमः सर्वशर्वशिवस्थाणुर्भूतादिर्निरव्ययः सम्भवो भावनो भर्ता प्रभव प्रभुरीश्वरः स्वयंभू स्वयं शम्भुरादित्य पुष्कराक्षो महासना अनादिनिधनो धातो धाता विधाता प्रमेयो केश पद्मनाभो प्रभु विश्वकर्मा मनुस्त्वष्टा स्तविष्टस्तविरो ध्रुवः अग्राह्य शाश्वतः कृष्णो लोहिताक्ष प्रतर्दनः प्रभूतस्त्रिककुब्धाम पवित्रं मङ्गलं परम् ईशान प्राणद प्राणो ज्येष्ठ श्रेष्ठ प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमक्रमः अनुत्तमो दुरादर्श कृतज्ञ कृतिरात्मवान् सुरेश शरणं शर्म विश्वरेता प्रजाभवः असंवत्सरो व्याल प्रत्यय सर्वदर्शनः अजः सर्वेश्वर सिद्ध सिद्धिः सर्वादिरच्युतः वृषाकपिरमेयात्मा सर्वयोग विनिसृतः वसुर्वसुवन्मनः सत्य सत्व समात्मा समित समः अमोघ पुंडरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा बभ्रुर् विश्वयोनिशुचिश्रवाः अमृत शाश्वत स्थाणुर्वरारोहो मातपाः सर्वगः सर्वविद्भानुर्विश्वक्सेनो जनार्दनः वेदो वेदविदव्यङ्गो वेदाङ्गो वेदवित् कविः लोकाध्यक्ष सुराध्यक्षो धर्माध्यक्ष कृताकृतः चतुरात्मा चतुर्व्यः चतुर्द्रंष्ट चतुर्भुजः ब्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः अनघो विजयो जेता विश्वयो निपुनर्वसुः उपेन्द्रो वामन प्रांशुर अमोघ शुचिरूर्जित अतीन्द्र संग्रह सर्गो धृतात्मा नियमो यमः वेद्यो वैद्य सदा योगी विरह माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देशो पुरुष श्रीमान् अमेयात्मा महाद्रिदृक् महेश्वासो महीभर्ता श्रीनिवास सतांगतिः अनिरुद्ध सुरानंदो गोविंदो गोविदांपतिः मरीचिर्दमनो हंसचूपर्णो भुजगोत्तमः हिरण्यनाभ सुतपाप पद्मनाभ प्रजापतिः अमृत्य सर्वदृक्सिंह संधाता संधिमान स्थिरः अजोदुर्मर् शरणशास्ता विष्णुतात्मा सुरारिः गुरुतमोधाम सत्य पराक्रमः निमिषो निमिषस्रग्वी वाचस्पतिरुदारधीः अग्रणिर्ग्रामणि श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षस सहस्रपाद आवर्तनो निवृत्तात्मा संवृत्त संप्रमर्दनः असंवर्तको वन्दिर अरिनो अनिलो धमीधरः सुप्रसाद प्रसन्नात्मा विश्वधृक् विश्वभुक् विभुः सत्कर्ता सत्कृत साधुर्जन्दुर्नारायणो नरः असंख्यो प्रमेयात्मा विशिष्ट शिष्ट कृच्छुचिः सिद्धार्थ सिद्ध संकल्प सिद्धि साधना वृषाहि वृषभो विष्णुर्विश्वपरभा विशोदरः वर्धनो वर्धमानश्च विविध श्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः नैकरूपो बृहद्रूपशिखि विष्टप्रकाशनः ओजस्तेजो द्रुतिधरः प्रकाशात्मा प्रतापनः दस्पष्टाक्षरो मंत्रश्चंद्रांशुर भास्कर द्युतिः अमृतांशुद्भवो भानुशशबिन्दु सुरेश्वरः औषधं जगतस्येतु सत्यधर्म पराक्रमः उतभव्यभवन्नाथ पवन पावनो नलः कामः कामकृत्कान्त काम कामप्रद प्रभुः युगाधिकृत युगावर्तो नैकमायो महाशनः अदृश्यो व्यक्तरूपश्च सहस्रजितदन्तजित् इष्टो विशिष्ट शिष्टेष्ट शिखण्डी नहुषो वृषा क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरा अच्युत प्रतित प्राणदो वासवानुजः अपान निधिरधिष्ठानम् अप्रमत्त प्रतिष्ठितः स्कन्दधरो दुर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानुर् आदिदेवः पुरन्दरः अशोकस्तारणस्तार शूरशौर्यर्जनेश्वरः अनुकूलशतावर्त पद्मी पद्मनिभेक्षणः पद्मनाभोदविन्दाक्ष पद्मगर्भ शरीरभृत् महार्दिवृद्धो वृद्धात्मा महाक्षो गरुडध्वजः अतुल शरभो भीमसमयज्ञो हविर्हरिः सर्वलक्षण लक्षणीयो लक्ष्मी लवान् समितिञ्जयः इक्षरो रोहितो मार्गो हेतुर्दामोदर सः
महीधरो महाभागो वेगवान मिताशनः उद्भवो क्षोभणो देव श्रीगर्भ परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहा व्यवसायो व्यवस्थान संस्थान स्थानदो ध्रुवः परदिस्परमस्पृष्टा तुष्टपुष्टः शुभेक्षणः रामो विरामो विरजो मार्गो नेयो नयो नेयः वीर शक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुंठ पुरुष प्राण प्राणद प्रणव प्रतु हिरण्यगर्भ शत्रुघ्नो व्याप्तो वायुर्दोक्षजा सुदर्शन काल परमेष्टि परिवृदः उग्र सर्वत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारस्थावरणस्थाणुर्प्रमाणं बीजमव्ययम् अर्थो महाकोशो महाभोगो महाधनः अनिर्विण्णस्वैष्ठविष्ठो भूर्धर्मयूपो महामखा नक्षत्र नेमिर नक्षत्री क्षम साम समीघना यज्ञ इजो मेजश्च कुतुस्सत्रं सतांगती सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमं सुवृत सुमुख सूक्ष्म सुखो सुघोष सुखद सुहृद मनोहरो जितक्रोधो विरबाहुर्विरारणा स्वापन स्ववशो व्यापी नैकात्मा नैककर्मकृत वत्सरो वत्सलो वत्सी गर्भोधनेश्वरा धर्मकृद्धर्मी सदसक्षरमक्षरम् अविज्ञाता सहस्रांशु विधाता कृतलक्षणः गभस्य नेभिः सत्त्वसीमो भूतमहेश्वरा आदिदेवो महादेवो देवेशो देवभृद्गुरु उत्तरो गोपतिर्गोप्ता ज्ञानगम्य पुरातनः श्रीरभूतभृद्भोक्ता कपीन्द्रो भूरि दक्षिणः त्वमपोमृतः सोम पुरुषित्पुरुषोत्तमा विनयो जय सत्यसन्धो दाचारः सात्वतां पति जीवो विनयिता साक्षी मुकुन्दो मितविक्रमः अम्बो निधिरनन्तात्मा महोदधिशयोऽन्तकः अजो महारस्वाभाव्योजिताम्बित्रप्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्मा त्रिविक्रमः महर्षि कपिलाचार्य कृतज्ञो मेदिनीपतिः त्रिदशाध्यक्षो महाशृङ्गकृतान्तकृत् महावराहो गोविंद सुषेण कनकांगति गुह्यो गभीरो गहनो गुप्तश्चक्र गदाधरः वेदास्वाङ्गोचित कृष्णो दृढसङ्कर्षणोच्युतः वरुणो वारुणो वृक्ष पुष्कराक्षो महामनाः भगवान् भगः नन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्य सहिष्णुर्गतिसत्तमः म्हणताय का ताई? सुधन्वाखंड परशुर्दारुणो द्रविणप्रदः म्हणा ताई. दिविस्पृक् सर्वदृग्व्यासो वाचस्पतिरयो निजः. ताई तुमचा आवाज खूप ब्रेक होतोय, तुम्ही खिडकीशी जाताय का? ओके बाहेर जा. सुधन्वाखंड त्रिसामासामगस्सा द्रविणपदा निजः श्रीसाम संन्यास आवाज ब्रेक वृक्षमशांतो. ताई आवाज ब्रेक दुसरीकडे होतोय का? जाते, एक खोलीत, मिनिट, सॉरी. घरात दुसरीकडे जा, बाल्कनीमध्ये जा जरा. हा दुसऱ्या खोलीत जाते. त्रिसामा साम गस्साम निर्वाणम भेषजम भिष संन्यास कृत्सम शांतो निष्ठा शांतिपरायणम शुभांग शांतिरस्रष्टा कुमुद कुवलेशयः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिवर्ती निवृत्तात्मा संक्षेप्ता क्षेमकृत् शिवः श्रीवत्सवक्षा श्रीवास श्रीपति श्रीमतां वरः श्रीधर श्रीनिवास श्रीजी श्रीविभावनः श्रीधर श्रीकर श्रेय श्रीमान लोकत्रयाश्रयः स्वक्षस्वङ्कश्यतानन्दो नन्दिर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्कीर्तिच्छिन्न संशयः उदीर्ण सर्वतच्चक्षुर अनिश शाश्वत स्थिरः भूषयो भूषणो भूतिर्विशोकशोकनाशनः अर्चिष्मादर्चित कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरत प्रद्युम्नो विक्रमः कालनेमिनी आवीर शौरीर सुरजनेश्वरः त्रिलोकात्मा त्रिलोकेश केशव केशिहारिः कामदेव कामपालक कामी कांतकृतागमः अनिर्देशव पूर्विष्णुर्वीरो नंतो धनञ्जयः ब्रह्मण्यो ब्रह्मकृत् ब्रह्मा ब्रह्म ब्रह्मविवर्धनः ब्राह्मणो ब्रह्मी ब्रह्मद्यो ब्राह्मणप्रियः महाक्रमो महाकर्मा महातेजामो रगः महाक्रतुर्महायज्वा महायज्ञो महावी सव्यस्तव प्रिया स्तोत्रम स्तुतिस्तोतारण प्रियः पूर्ण पुरयिता पुण्य पुण्य कीर्तिर्नामयः मनोजवस्तीर्थकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुवना हवी सद्गती सत्कृती सत्ता सद्बुती सत्परायणः शूरसेनो यदुश्रेष्ठ सन्निवासस्सु यामुनः
भूता वासो वासुदेव सर्वासु निलयो नलः दर्पहा दर्पदो दृप्तो दुर्धरोता पराजिता विष्णु विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्त शतमूर्तिशताननः एकोनैकस्तवक्क किं यत्तत्पदमुत्तरम् लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गश्चन्दनाङ्गदी विराविशमशून्यो घृताशीलश्चलश्चलः अमादिमानदो मान्यो लोकस्वामी त्रिलोकधृक् सुमेधामेधजोधन्यः सत्यमेधाधराधरः तेजोवृषोदुतिधरः सर्वशस्त्रभृताम्बरः प्रग्रहो निग्रहो व्यग्रो नैकभृङ्गो गदाग्रजः चतुर्मूर्तिश्चतुर्बाहुश्चतुर्व्यूहश्चतुर्गतिः चतुरात्मा चतुर्वेदविदेकपात् समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिः शुभाङ्गो लोकसारङ्गः सुतन्तुस्तन्तुवर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृताग्मः उद्भव सुंदर सुंदो रत्ननाभस्सु लोचनः अर्को वाजस्त नशृंगी जयंत सर्व विजयी सुवर्णबिंदु रक्षोभ्य सर्व वागीश्वरेश्वरः महारुदो महागर्तो महाभूतो महानिधि कुमुदक कंदरक कुंदक पर्जन्य पावनो नीला अमृतांशोऽमृतभुः सर्वज्ञ सर्वतोमुखा सुलभ सुहृद सिद्ध शत्रुजित शत्रुतापनः जक्रोधोदुम्बरोऽश्वत्थश्चाणूरान्ध्रनिषूदनः सहस्रार्जिः सप्तजिह्व सप्तैधा सप्तवाहनः अमूर्तिरनगोचिन्त्यो भयकृद्भयनाशनः अणुर्बृहत्कृशस्थूलो गुणवृन्निर्गुणो महान् अवधृत स्वास्य प्राग्वंशो वंशवर्धना भारभृत्कथितो योगी योगीश सर्वकामदा आश्रम श्याम सुपर्णो वायुवाना धनुर्धनो धनुर्वेदो दंडो दन्मयितालमा अपराजित सर्वसो नियंता नियमो यमः सत्ववान सात्विक सत्य सत्य धर्मपरायणः अभिप्राय प्रियार्होर प्रिय प्रीतिवर्धना विहाय सगतिर ज्योतिर सुरुचिर हुत भुक् विभु विरोचना सूर्य सविता रविलोचना अनंतो हुत भुक्ता सुखदो नैकजोग्रजः अनिर्विण्णसता मर्षि लोकाधिष्ठान मद्भुतः सनातनतम कपिरप्ययः स्वस्ति कृत स्वस्ति दक्षिणः अरौद्र कुंडली चक्री विक्रम विरजित शासिनः शब्दातिक शब्द सह शिशिर शर्वरीकरः अक्रूरप्येशलो दक्षो दक्षिण क्षमिणांबरः विद्वत्तमो वीतभय पुण्य श्रवण कीर्तनः उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः विरारक्षण संतो जीवन पर्यवस्थिता अनंत रूपोऽनंत श्रीर्जित मन्युर्भापया चतुरस्रो गभीरात्मा विदुषो व्याधिशो दिशा अनादिर्भूर्भो लक्ष्मी सुवीरो रुचिरांगदा जननो जन्म जन्मादिर्भीमो भीम पराक्रमा आधार निलयो धाता पुष्पः सप्रजाग्रह प्रजागरः ऊर्ध्वगः सत्पथाचार प्राणद प्रणवपणः प्रमाणं प्राणनिलय प्राणभृत् प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्म मृत्युजराधिका भूर्भुवः स्वस्त रुस्तार सविता प्रपितामहः यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः यज्ञभृत् यज्ञकृत् यज्ञभुक् यज्ञसाधना यज्ञान्तकृत् यज्ञकुह्यम् अन्नमन्नाद एव च आत्मयोनिस्वयं जातो वैखानस्सामगायनः देवकीनन्दन स्रष्टा क्षितिशपापनाशनः शङ्खबृन्नन्दकी चक्री शार्ङ्गनन्दवागदाधरः तथाङ्गपाणि रक्षभ्य सर्वप्रहरणायुधः शङ्खबृन्नन्दकी चक्री शार्ङ्गधन्वागदाधरः तथाङ्गपाणि रक्षभ्य सर्वप्रहरणायुधो ओम नम इति. नमस्कार. सुरू करू जय का? श्री कृष्ण. हो, जय श्री कृष्ण. ते घ्या. ओम विश्वं विष्णुर्वषट्कारो भूतभव्यभवत्प्रभुः भूतकृद्भूत भृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदान्नेता प्रधानपुरुषेश्वरः नारसिंह वपुः श्रीमान् केशवः पुरुषोत्तमः सर्वः सर्वः शिवस्थाणुर्भूतादिर्निधिरव्ययः सम्भवो भावनो भर्ता प्रभवः प्रभुरीश्वरः
स्वयंभुः शम्भुरादित्यः पुष्कराक्षो महास्वनः अनादिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो ऋषिकेशः पद्मनाभो मरप्रभुः विश्वकर्मा मनुस्त्वष्टा स्थविष्ठः स्थविरो ध्रुवः अग्रायः शाश्वतः कृष्णो लोहिताक्षः प्रतर्धनः प्रभूत श्रीककुब्धामं पवित्रं मङ्गलं परम् ईशान प्राणद प्राणो ज्येष्ठः श्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमक्रमः अनुत्तमो दुराधर्षः कृतज्ञः कृतिरात्मवान् सुरेशः शरणं शर्म विश्वरेताः प्रजाभवः अहः संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धः सिद्धि सर्वाधिरुच्युतः वृषा कपिरमेयात्मा सर्वयोगविनिसृतः वसुर्वसुमना सत्यः समात्मा संमितः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा बभ्रुर्विश्वयोनिः शुचिश्रवाः अमृतः शाश्वतस्थाणुर्वरारोहो महातपाः सर्वगः सर्वविद्भानुर्विश्वसेनो जनार्दनः वेदो वेदविदव्यांगो वेदांगो वेदवित्कविः लोकाध्यक्षसुराध्यक्षो धर्माध्यक्ष कृताकृतः चतुरात्मा चतुर्व्यूहश्चतुर्दंश्चतुर्भुजः भ्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः अनघो विजयो जेता विश्वयोनिः पुनर्वसुः उपेन्द्रो वामनः प्रांशुर् अमोघः शुचिरुर्जितः अतीन्द्रः संग्रहः सर्गो धृतात्मा नियमो यमः वेद्यो वैद्यः सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाधुतिः अनिर्द्वेषवपुः श्रीमान् अमेयात्मा महाधिदृक् महेश्वासो महीभर्ता श्रीनिवासः सतां गतिः अनिरुद्धः सुरानन्दो गोविन्दो गोविन्दाम्पतिः मरीचिर्दमनोहंसः सुपर्णो भुजगोत्तमः हिरण्यनाभः सुतपाः पद्मनाभः प्रजापतिः अमृत्यः सर्वधृकसिंहः सन्धाता सन्धिमा स्थिरः अजो दुर्मर्षणः शास्ता विश्रुतात्मा सुरारिहा गुरुर्गुरुत्तमो धामः सत्यः सत्यपराक्रमः निमिषो निमिषस्त्रग्वि वाचस्पतिरुदारधीः अग्रणी ग्रामणि श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपात् आवर्तनो निवृत्तात्मा संवृत्तः संप्रमर्दनः अहः संवर्तको वह्निरनिलो धरणीधरः सुप्रसादः प्रसन्नात्मा विश्वधृग् विश्वभुग्विभुः सत्कर्ता सत्कृतः साधुर्जहनुर्नारायणो नरः असंख्येयो प्रमेयात्मा विशिष्टः शिष्टकृच्छुचिः सिद्धार्थः सिद्धसंकल्पः सिद्धिदः सिद्धिसाधनः वृषा हि वृषभो विष्णुर्वृषपर्वा वृषोधरः वर्धनो वर्धमानश्च विविक्तः शुचिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः नैकरूपो बृहद्रूपः शिपिविष्टः प्रकाशनः ओजस्तेजोधुतिधर प्रकाशात्मा प्रतापनः रुद्धः स्पष्टाक्षरो मन्त्रश्चन्द्रांशुर्भास्करद्युतिः अमृतांशुद्भवो भानुः शशबिन्दुः सुरेश्वरः औषधै जगतः सेतुः सत्यधर्मपराक्रमः भूतभव्यभवन्नाथः पवनः पावनो नलः कामः कामकृत्कान्तः कामः कामप्रदः प्रभुः युगादिकृदुगावर्तो नैकमायो महाशनः अदृश्यो व्यक्तरूपश्च सहस्रजिदनन्तजित् इष्टो विशिष्टः शिष्टेष्टः शिखण्डी नहुषो वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युतः प्रथितः प्राणः प्राणदो वासवानुजः
अपान्निधिरधिष्ठानम् अप्रमत्तः प्रतिष्ठितः स्कन्दस्कन्दधरो धूर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानुरादिदेवो पुरन्दरः अशोकस्तारणस्तारः शूरः शौरिर्जनेश्वरः अनुकूलशतावर्तः पद्मी पद्मनिभेक्षणः पद्मनाभो रविन्दाक्ष पद्मगर्भः शरीरभृत् महर्धिर्वृद्धो वृद्धात्मा महाक्षो गरुडध्वजः अतुलशरभो भीमः समयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीर्वान् समितिञ्जयः वीक्षरो रोहितो मार्गो हेतुर्दामोदरः सहः महीधरो महाभागो वेगवान् मिताशनः उद्भवक्षोभणो देवः श्रीगर्भः परमेश्वरः कर्णं कारणं कर्ता विकर्ता गहनो गुहः व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः परर्धिः परमस्पष्टः तुष्टः पुष्टः शुभेक्षणः रामो विरामो विरजो मार्गो नेयो नयो नयः वीरः शक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवः पृथुः हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुरधोक्षजः ऋतुः सुदर्शनः कालः परमेष्टिः परिग्रहः उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारस्ता स्थावरस्थाणुः प्रमाणं बीजमव्ययम् अर्थोऽनर्थो महाकोशो महाभोगो महाधनः अनिर्विण्णस्थविष्ठो भूर्धर्मयूपो महामखः नक्षत्रनेमिर्नक्षत्री क्षमः क्षामः समीहनः यज्ञयुज्यो महेजश्च कृतुं सत्रं सताङ्गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुव्रतः सुमुखः सूक्ष्मः सुघोषः सुखुदः सुहृत् मनोहरो जितक्रोधो वीरबाहुर्विदारणः स्वापनः स्ववशो व्यापी नैकात्मा नैककर्मकृत् वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वरः धर्मकृद्धर्मी सदसत्क्षरमक्षरम् अविज्ञाता सहस्रांशुर्विधाता कृतलक्षणः गभस्तिनेमिः सत्त्वस्थः सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृद्गुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः शरीरभूतभृद्भोक्ता कपीन्द्रो भूरिदक्षिणः सोमपो मृतपः सोमः पुरुजित् पुरुषोत्तमः विनयो जय सत्यसन्धो दाशार्य सात्वतां पतिः जीवो विनेता साक्षी मुकुन्दो मितविक्रमः अम्भोनिधिरनन्तात्मा मोहोदधीशयोऽन्तकः अजो महार्ह्य स्वाभाव्यो जिता मित्रः प्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्मातिविक्रमः महर्षिः कपिलाचार्यः कृतज्ञो मेदिनीपतिः त्रिपदस्त्रिदशादक्षो महाशृङ्गः कृतान्तकृत् महावराहो गोविन्दः सुषेणः कनकाङ्गदिः गुह्यो गभीरो गहनो गुप्तश्चक्रगदाधरः वेदास्वाङ्गोजितः कृष्णो दृढसङ्कर्षणोच्युतः वरुणो वारुणो वृक्षः पुष्कराक्षो महामनाः भगवान् भगानन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्यः सहिष्णुर्गतिसत्तमः सुधन्वा खण्डपरशुर्दारुणो द्रविणप्रदः दिविस्पृक् सर्वदृग्व्यासो वाचस्पतिरयो निजः त्रिसामा सामगः साम निर्वाणं भेषजम्भिषक् सन्न्यासकृच्छमः शान्तो निष्ठा शान्तिः परायणं शुभाङ्गः शान्तिदः स्रष्टा कुमुदः कुवलेशयः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिवर्ती निवृत्तात्मा संक्षेप्ता क्षेमकृच्छिवः
श्रीवत्सवक्ष श्रीवाषः श्रीपतिः श्रीमतांवरः श्रीधः श्रीशः श्रीनिवासः श्रीनिधिः श्रीविभावनः श्रीधरः श्रीकरः श्रेयः श्रीमालोकत्रयाक्षयः स्वक्षश्वङ्गः शतानन्दो नन्दिर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्कीर्तिश्छिन्न संशयः उदीर्णः सर्वतः चक्षुर् अनीशः शाश्वतः स्थिरः भूषयो भूषणो भूतिर्विशोकः शोकनाशनः अर्चिष्मानर्चितः कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरधः प्रद्युम्नो मितविक्रमः कालनेमि निहावीरः शौरिर्शूरजनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवः केशिहा हरिः कामदेवः कामपालः कामीकान्तकृतागमः अनिर्द्वेषवपुर्विष्णुर्वीरोऽनन्तो धनञ्जयः ब्रह्मण्यो ब्रह्मकृद्ब्रह्म ब्रह्म ब्रह्म विवर्धनः ब्रह्मविद् ब्रह्मणो ब्रह्मी ब्रह्मज्ञो ब्रह्मण प्रियः महाक्रमो महाकर्मा महातेजा महोरगः महाक्रतुर्महायज्वा महायज्ञो महाहविः स्तव्यस्तव प्रियस्तोत्रम् स्तुतिस्तोतारणः प्रियः पूर्णः पुरैता पुण्यः पुण्यकीर्तिरनामयः मनोजवस्तीर्थकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुमनाहविः सद्गति सत्कृति सत्ता सद्भुक्ति सत्परायणः शूरसेनो यदुश्रेष्ठः सन्निवासः सुयामुनः भूतावासो वासुदेवः सर्वासु नीलयो नलः दर्पः दर्पदो दृप्तो दुर्धरोऽथा पराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्तः शतमूर्तिशताननः एकोनैकसवः कः किं यत्तत्पदमनुत्तमम् लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गश्चन्दनागदी वीरः विषमः शून्य धृताशीलश्चलश्चलः अमानी मानदो मान्यो लोकस्वामी त्रिलोकधृक् सुमेधा मेधजो धन्यः सत्यमेधाधराधर तेजो वृषो धुतिधरः सर्वशस्त्रं भृतांबरः प्रग्रहो निग्रहो व्यग्रो नैकशृङ्गो गदाग्रजः चतुर्मूर्तिश्चतुर्बाहुश्चतुर्व्यूहश्चतुर्गतिः चतुरात्मा चतुर्भावश्चतुर्वेदविदेकपात् समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिः शुभांगो लोकसारंगस्तुतस्तुस्तंतुवर्धनः इंद्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवः सुंदरः सुंदो रत्ननाभः सुलोचनः अर्को वाजसनः शृंगी जयन्तः सर्वविजयी सुवर्णबिन्दुरक्षोभ्यः सर्ववागीश्वरेश्वरः महारुदो महागर्तो महाभूतो महानिधिः कुमुदः कुन्दरः कुन्दः पर्जन्यः पावनो नीलः अमृताशो मृतवपुः सर्वज्ञः सर्वतोमुखः सुलभः सुलभः सुरतः सिद्धः शत्रुजिच्छत्रुतापनः निग्रोधोदुम्बरोश्वस्तश्चाणूरान्द्रनिषूदनः सहस्रार्जिः सप्तजिह्वः सप्तैधां सप्तवाहनः अमूर्तिरनघोचिन्त्यो भयकृद्भयनाशनः अणुबृहत् वृषस्थूलो गुणभृन्निर्गुणो महान् अधृतः स्वधृतः स्वायः प्राग्वंशो वंशवर्धनः भारभृत् कथितो योगी योगीश सर्वकामदः आशमक्षमणक्षामः सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमयिता दमः अपराजितः सर्वसहो नियन्ता नियमो यमः
सत्ववान् सात्विक सत्य सत्य धर्म परायणः अभिप्रायः प्रियार्होरः प्रियकृत् प्रीतिवर्धनः विहाय गतिर्ज्योतिः सुरुचिर्हुत् भुग्विभुः रविर्विरोचनः सूर्यः सविता रविलोचनः अनन्तो हुतभुग्भोक्ता सुखदो नैकजोऽग्रजः हरिर्विण्णः सदामर्षि लोकाधिष्ठानमुद्भूतः सनातनतमः कपिलः कपिरप्ययः स्वस्तिदः स्वस्ति कृत्स्वस्ति स्वस्ति भुक् स्वस्ति दक्षिणः अरौद्रः कुण्डली चक्री विक्रम्योर्जितशासनः शब्दातिगः शब्दसः शिशिरः शर्वरीकरः अक्रूरः पेशलो दक्षो दक्षिणः क्षमिणाम्बरः वीद्वत्तमो वीतभयः पुण्यश्रवणकीर्तनः उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्नाशनः वीरः रक्षणः सन्तो जीवनः पर्यवस्थितः अनन्तरूपो नन्तर्षीजितमन्युर्भयापहः चतुरस्रो गभीरात्मा विदिशो व्यादिशो दिशः अनादिर्भूर्भुवो लक्ष्मी सुवीरो रुचिराङ्गदः जननो जनजन्मादिर्भीमो भीमपराक्रमः आधारनीलयो धाता पुष्पहासः प्रजागरः ऊर्ध्वः सत्पथाचारः प्राणदः प्रणवः पणः प्रमाणं प्राणनीलयः प्राणभृत् प्राणजितिवनः तत्त्वं तत्त्वविदेकात्मा जन्म मृत्युजरातिगः भूर्भुवः स्वस्तरुस्तारः सविता प्रपितामहः यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः यज्ञभृद्यज्ञकृद्यज्ञी यज्ञभुग्यज्ञसाधनः यज्ञान्तकृद्यज्ञगुह्यम् अन्नमन्नाद एव च आत्मयोनिः स्वयं जातो वैखानः सामगायनः देवकी नंदन स्रष्टा क्षितीशः पापनाशनः शंखभृन्नन्दकी चक्री शारंगधन्वा गदाधरः रथांगपाणिरक्षोभ्यः सर्वप्रहरणाउदः शंखभृन्नन्दकी चक्री शारंगधन्वा गदाधरः रथांगपाणिरक्षोभ्यः सर्वप्रहरणाउदः सर्वप्रहरणाउद ओम नमः इतीदं कीर्तनीयस्य